यं सं वीं धूं ऐं वीं हां शां निजाग्रां त्रोटे त्रोटे दीपं गुरुगण स्वाहा पां पीं पूं पार्वती पूर्णा खां खीं क्लीं केचरी तदा सां सीं सूं सप्तधी सेव्यं मंत्रसिद्धं कुरुष्वे नमः स्वाहा इदन्तपुञ्जगासूत्रं मन्त्रं जागर्ते हेतवे अभक्तैने वदातव्यं गोविन्दं रक्ष पार्वती नमः स्वाहा एस् पुञ्जगा या देवी हिरस्वती द्वाडेतु न तस्यं जायते सिद्धिर्नन्दं क्रोधनं यथा नमः स्वाहा यदि श्रीं किञ्जगासूत्र महादेवी दिव्यमङ्गल चरणारविन्दार्पणमस्तु तथास्तु ओम अस्य श्री चंडीकवचस्य ब्रह्मार्षिः अनुष्ठुप् छन्दः चामुण्डा देवता अंकन्या शुक्रमात्रो देवीजं नवावर्णमन्त्रशक्तिः दिग्बन्धनः अस्य देवता सत्वं श्री धर्मप्पा प्रीत्यर्थे सप्तपाठं जपेन विनियोगः नमः चण्डिकायै नमः स्वाहा मार्कण्डोवाच नमः स्वाहा ओम यत्पुष्यं वर्धते यत्पुष्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यति तात्यातं तन्मे ब्रूहि पितामह नमः स्वाहा ब्रह्मोवाच नमः स्वाहा अस्ति गुह्यतमं विप्रा सर्वभूतोपकारकम् इतेभ्यास्तोकोचं पुण्यं तच्छृण्वन्तु महामुने नमः स्वाहा प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारी नमः स्वाहा तृतीयं चन्द्रघण्टेति पुष्पाक्षतुर्दकं नमः स्वाहा पंचमं जगत्स्कन्धमातेति षष्ठं कात्यायनी च नमः स्वाहा सप्तमं कालरात्रि च महागौरी अष्टमं नमः स्वाहा नवं सिद्धिदात्री च नवगर्भगीता नमः स्वाहा युक्तानि नामानि ब्रह्मणेव महात्मने नमः स्वाहा अग्नादक्षमाणास्तु शत्रुमध्ये गतवर्णे नमः स्वाहा विषमे दुर्गमे चैव भयात् शरणार्था नमः स्वाहा निदेशे जायते सिद्धिं निदेशं जायते किञ्चित् शुभं न सङ्कटे नमः स्वाहा नावदन्तस्य पश्यामि शोकदुःखं भयं नहि नमः स्वाहा एस्तु भक्त्यास्मृतानूनां येषां प्रजायते नमः स्वाहा ते तस्य ते त्वं स्मरन्ति देवेशे रक्षसेतां न संशय नमः स्वाहा वेद संस्थादुषामुण्डा वाराही महिषवासना नमः स्वाहा ऐन्द्रीयसमारूढा वैष्णवी गरुडा नमः स्वाहा माहेश्वरुषारूढा कौमारी सिंहवाहन नमः स्वाहा लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया नमः स्वाहा श्वेतरूपाधरा देवी ईश्वरी वृषवाहन नमः स्वाहा ब्राह्मी अंशसमारूढा सर्वावर्णभूषिता नमः स्वाहा इत्येतामा सर्वा सर्वयोगा संस्कृता नमः स्वाहा नानावर्णशोभाढ्या नानारत्नोपशोभिता नमः स्वाहा दृश्यते रथमारूढा देव्या क्रोधसमाह्ला नमः स्वाहा शङ्खं चक्रं गदां शक्ति हलं च मुसलायुधं नमः स्वाहा केडकं तोमरं चैव परशुं पाशमेव च नमः स्वाहा कुन्तायुधं त्रिशूलश्च सार्गमायुधमर्तमं नमः स्वाहा दैत्यानां देहनाशाय भक्तानां च नमः स्वाहा दार्यत्यायुधानित्यं देवानां च हिताय वै नमः स्वाहा नमस्ते सु महारौद्रे महाघोरे महास्य महाघोरे पराक्रमे नमः स्वाहा महाबले महात्साहे महाभिघ्नासि नमः स्वाहा त्राहिमान्ते दुष्प्रेक्षे शत्रूणाभिवर्ति नमः स्वाहा प्राचां रक्षु मामैन्द्री आग्नेयामग्निदेवता नमः स्वाहा दक्षिणेव तु वाराही नैऋत्यां खड्गधारि नमः स्वाहा प्रतीचामरुणे रक्षे वायुं मृगवाहि नमः स्वाहा उदीचां पादकौमारी ऐशान्यां सूरधारि नमः स्वाहा ऊर्ध्वं ब्रह्मेण मे रक्षे ततस्तात् वैष्णवी तथा नमः स्वाहा एवं दशदिशो रक्षे चामुण्डा शिववाहन नमः स्वाहा जया मे जागृतः पादो विजया पादपुष्पता नमः स्वाहा अर्जितावां पार्श्वेषु दक्षिणेदु चापराजिता नमः स्वाहा श्रीकामोद्योगिनी रक्षे भूमा मूर्ति व्यवस्थिता नमः स्वाहा
मालाधरी ललाटे च ध्रुवे रक्षेत यशस्विनो नमः स्वाहा त्रिशूले च भुजोर्मध्ये यमघण्टा च नासिके नमः स्वाहा शङ्खने च शिशोर्मध्ये स्तोत्रयोर्भारवासे नमः स्वाहा कपोलो कालिका रक्षेत् कर्णमूले तु शाङ्कर नमः स्वाहा नासिकायां सुगन्धी च उष्टरोचे च चिका नमः स्वाहा आदरे च मृदकला जिह्वा यात्र सरस्वती नमः स्वाहा दत्तं रक्षेत् कौमारी कण्ठदेशे चण्डिका नमः स्वाहा घण्टिकायां चन्द्रघण्टा च महामाया च तालिके नमः स्वाहा कामाक्षी च रक्षेत् वाचं मे सर्वमङ्गला नमः स्वाहा ग्रीवायां भद्रकाली च पुष्पवक्षे धनुर्धरे नमः स्वाहा नीलग्रीवा भयकण्ठे नलको भरी नमः स्वाहा स्कन्दयोर्धन्ये रक्षेत् बाहुं मे वदधार नमः स्वाहा हस्तयोर्धन्ये रक्षेत् अम्बिका चाम्बीश्चा नमः स्वाहा नकां चूलेश्वरी रक्षेत् वृक्षो रक्षेत् चूलेश्वर नमः स्वाहा स्तनोर्रक्षेत् महादेवी मनः शोकविनाशिनी हृदयललिता देवी उदरे शूलधार नमः स्वाहा नामे च कामणे रक्षेत् गुह्यं गुहेश्वरी तदा नमः स्वाहा पूतना कामे रङ्गुदे महिषवास नमः स्वाहा कट्टं भगवती रक्षेत् जारणे विद्यावासे नमः स्वाहा जम्बे महाबला रक्षेत् सर्वकामप्रदाय नमः स्वाहा गुरुजोर्नासिनीं च पादपुष्टे दुसेयसी नमः स्वाहा पादाकुलेषु श्रीरक्षेत् पदस्थादस्थलवासिन नमः स्वाहा नखादर्शकलादी च केशयोश्चोद्भूत्मकेसि नमः स्वाहा रोमकूपेषु कौबेरे चम्पाकरीश्वरि तथा नमः स्वाहा रक्तमब्जां सवांसांस्तां मेधांसि पादति नमः स्वाहा अन्त्राणि कालरात्रि च पित्तं चौडेश्वर नमः स्वाहा पद्मावती पद्मकोशे कपे चूडमणिस्तदा नमः स्वाहा ज्वालामुखी नखज्वालामभयम् अभये सर्वसन्निषु नमः स्वाहा शुक्रं ब्रह्माण्डमे रक्षेत् छायां छत्रे श्रीददा नमः स्वाहा अहङ्कारं मनोबुद्धिं रक्षत् मे धर्मधार नमः स्वाहा प्राणापानतथाव्यानो उदानं च समानकं नमः स्वाहा वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभनं नमः स्वाहा रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनि नमः स्वाहा सत्त्वं रजस्तमश्चैव रक्षे नारायणी सदा नमः स्वाहा आयु रक्षेत् वाराये धर्मं रक्षत वैश्रवणः नमः स्वाहा जः कीर्तिं च लक्ष्मीं च धनयां विद्या च धनं विद्यां च शक्तिं नमः स्वाहा गोत्रमिन्द्रान् मे रक्षेत् स्वपशुन् मे रक्षत चण्डिके नमः स्वाहा पुत्रान् रक्षेत् महालक्ष्मी भार्यं रक्षत भैरवी नमः स्वाहा मन्त्रणाः सुपदा रक्षेत् मार्गं क्षेमकरी तदा नमः स्वाहा राजद्वारे महालक्ष्मी विजया सर्वतः सिता नमः स्वाहा रक्षाहीनं यत्सानं वजितं कवचे नर्दो नमः स्वाहा तत्सर्वं रक्ष मे देवी धियन्ते पावनास्य नमः स्वाहा पादमेके न कच्चेतो यदच्चेचु भवात्मना नमः स्वाहा कवचेनावृतो नित्यं यत्र यत्रैव गच्छति नमः स्वाहा तत्र तत्रालाभस्य विजयः सर्वकामिका नमः स्वाहा यं यं चिन्तयते कामं तं प्राप्नोति सम्पदं नमः स्वाहा प्राप्नोति चित्तं नमः स्वाहा परमेश्वरतुलं प्राप्य यो भूतले पुमान् नमः स्वाहा निर्भयो जायते मर्त्यः सङ्ग्रामेषु पराजिता नमः स्वाहा त्रयेक्षुतो भवेत् पूज्यं वचेनावृतं पुमान् नमः स्वाहा इदं तु देव्याः कवचं देवानामापि दुर्लभं नमः स्वाहा यः पठेत् प्रेतो नित्यं त्रिसंज्ञः सिद्धयान्विता नमः स्वाहा देवी कला भवेत् तस्यां त्रैलोक्यं पराजिता नमः स्वाहा जीवेत् वर्षशतं सङ्ग्रामे अमृतम् अपमृत्य विवर्जति नमः स्वाहा नास्य नश्यतः व्यतः सर्वे लोका विस्फोटकयतः नमः स्वाहा स्थावरजंगं चैव कृतिकं च जपराजितं नमः स्वाहा अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले नमः स्वाहा भूचराख्ये च राचैव जलजाचोपदेशिका नमः स्वाहा सहजाकुलजामाला शाकिनी ढाकिनीस्तदा नमः स्वाहा आन्तक्षचराघोरा डाकिन्या च महाबला नमः स्वाहा यः उदक्षाचश्च यक्षगन्धर्वराक्षसा नमः स्वाहा ब्रह्मराक्षसवेताला कूष्मा भैरवा यदा नमः स्वाहा नश्यन्ति तस्य कवचैर्हृदि संस्थिते नमः स्वाहा मानोन्नत
त्वेराग्ने तेजस्वृद्धिकरं परं नमः स्वाहा सदावर्ते सोऽपि कीर्तिमण्डलभूतले नमः स्वाहा जपेत् सत्सति संचण्डिकं कृत्वा कवचं पुरा नमः स्वाहा यावत् भूमण्डलं तत्तैव सदैव वलकान् नमः स्वाहा तावत् तिष्ठति मेधान्या तदेव पुत्रपौत्रिकीं नमः स्वाहा देहेतु देहं परमं स्थानं यत्पुरीत् सुवैर्दुर्लभं नमः स्वाहा प्राप्नोति पुरुषो नित्यं महामाया प्रसादः नमः स्वाहा लभ्यते परं रूपं शिवेन सह मोदते नमः स्वाहा ॐ नमः स्वाहा न श्रीदेवी कवच महादेवी पादारविन्दार्पणमस्तु नमः चण्डिकायै नमः स्वाहा मार्कण्डो वाच नमः स्वाहा ॐ जयन्ती मङ्गलाकाली भद्रकाली कुमारिणी दुर्गाक्षमा स्वाधाप्री स्वाहा स्वधानमोऽस्तुते नमः स्वाहा जयत्वं देवी चामुण्डे जय भूतातिहारिणी जय सर्वते देवी कालरात्रि नमोऽस्तुते नमः स्वाहा मणिर्विघ्नाभिघ्नात्वरदे नमः रूपं देह जयन्तेहि यशो देहि विचोजहि नमः स्वाहा महिषासुरनासी भक्तानां सुपदे नमः रूपं देह जयन्तेहि यशो देहि विचोजहि नमः स्वाहा रक्तबीजवदे देवी चण्डमुण्डविनाशिनी रूपं देह जयन्तेहि यशो देहि विचोजहि नमः स्वाहा शुम्भस्यैव शुम्भस्य धूम्राक्षस्य मध्यनि रूपं देह जयन्ते यशो देहि द्विजोजहि नमः स्वाहा वन्दतां ये देवी सर्वसौभाग्यदायिनी रूपं देह जयन्ते यशो देहि द्विजोजहि नमः स्वाहा आचिन्यगुरुप्रचेते सर्वशत्रुविनाशिनी रूपं देह जयन्ते यशो देहि द्विजोजहि नमः स्वाहा नतेभ्यः सर्वधा भक्त्या चण्डिके दुर्तापहे रूपं देह जयन्ते यशो देहि द्विजोजहि नमः स्वाहा स्वभ्यो भक्तिपूर्वात् चण्डिके व्यानासिनी रूपं देह जयन्ते यशो देहि द्विजोजहि नमः स्वाहा चण्डिके अर्चयन्ति भक्तिताः रूपं देह जयन्ते यशो देहि द्विजोजहि नमः स्वाहा देहि सौभाग्यमारोग्यं देहि वेदतरं सुखं रूपं देह जयन्ते यशो देहि द्विजोजहि नमः स्वाहा विदेहि दण्डस्य विदेहि बलपञ्चकैः रूपं देह जयन्ते यशो देहि द्विजोजहि नमः स्वाहा विदेहि देवी कल्याणं विदेहि वरमां श्रियं रूपं देह जयन्ते यशो देहि द्विजोजहि नमः स्वाहा सुरासुरसुररत्नाकृष्टे श्रीणेम्बिके रूपं देह जयन्ते यशो देहि द्विजोजहि नमः स्वाहा विद्यावर्णं यशस्वन्तं लक्ष्मीवन्दनं गुरुः रूपं देह जयन्ते यशो देहि द्विजोजहि नमः स्वाहा प्रचण्डदर्पज्ञे चण्डिके प्रतायमे रूपं देह जयन्ते यशो देहि द्विजोजहि नमः स्वाहा चतुर्भुते चतुर्वक्ते संस्थिते परमेश्वरी रूपं देह जयन्ते यशो देहि द्विजोजहि नमः स्वाहा कृष्णे संस्कृते देवी सत्त्वा भक्ता सदाम्बिके रूपं देह जयन्ते यशो देहि द्विजोजहि नमः स्वाहा हिमाचलस्थानादा संस्थिते परमेश्वरी रूपं देह जयन्ते यशो देहि द्विजोजहि नमः स्वाहा इंद्राणि पत्नी सद्भावभूते परमेश्वरी रूपं देह जयन्ते यशो देहि द्विजोजहि नमः स्वाहा देवी प्रचंडदौर्भ्यङ्गे देकल्पविनाशिनी रूपं देह जयन्ते यशो देहि द्विजोजहि नमः स्वाहा देवी वक्रद्वामादतानन्दे देयम्बिके रूपं देह जयन्ते यशो देहि द्विजोजहि नमः स्वाहा पट्टिमणोरमां देवी मनोवृत्तानुसारिणां तारिणां दुर्गसंसारां सागरसुखोद्भवं नमः स्वाहा यदा स्तोत्रं पठेत् तत्तु महास्तोत्रं पठेत् नरः सप्तशक्ति संयमरवाप्नोति सम्पदां नमः स्वाहा अदादाः अर्गला स्तोत्रं महादेवी पादारविन्दार्पणमस्तु अदकीलकः नमः चण्डिकायै नमः स्वाहा मार्कण्डो वाच नमः स्वाहा त्वां विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयःप्राप्तिनिमित्तं निमित्ताय नमः सर्वसोमार्धधारिणे नमः स्वाहा सर्वमेतादिविजयानि यावन्मन्त्राधिकलं नमः स्वाहा सोऽभिक्षेमवाप्नोति सततं तत्र नमः स्वाहा सिद्धस्य सिद्ध्यन्तुषापनादीनि वसूनानि सकलान्यपि नमः स्वाहा एतानि श्रुतं देवी स्तोत्रमन्त्रेण सिद्ध्येति नमः स्वाहा ॐ नमं प्रणवशतं तत्र न किञ्चिदीरव
नकिं नपिं नकिं चदपि विद्यते नमः स्वाहा वीणा जाप्येन सिद्ध्येतो सर्वमुच्चाटादिकं नमः स्वाहा समग्रस्य समग्रनापादिसिद्ध्यन्ति लोकशङ्कामिमां धरा नमः स्वाहा रुद्वाणि मन्त्रा पुत्राणि मन्त्रयामासा सर्वमेमामिदं शुभं नमः स्वाहा स्तोत्रं वै चण्डिकायास्तो तस्य गुप्ताचकारः नमः स्वाहा साप्तास्य समाप्तिर्नश्च पुण्यस्य तां यथा वर्णियन्त्रं नमः स्वाहा सोमेक्षरमाप्नोति सर्वमेवं न संशयः नमः स्वाहा कृष्णया वा चतुर्थ्यस्य श्यामा कृष्णायां वा चतुर्दश्यां अष्टमायां समाप्त्यः नमः स्वाहा ददाति प्रतिगृह्णाति नन्दस्तीव वसादिता नमः स्वाहा इत्थं रूपेण कीलेन महादेवेन कीर्तनं नमः स्वाहा न्यूनश्कीपं विधायेन नित्यं जपेति सुस्फुटं नमः स्वाहा ससिद्धस्य गणस्सोऽपिं अन्तर्भोजायते नमः स्वाहा न चैव व्याप्यतस्य भयं पापीह जायते नमः स्वाहा नवमृत्युवसंयाति मृत्यो मोक्षमाप्यात् नमः स्वाहा नाथ प्रारब्धपूर्वीता नपुर्वाणो विनश्यते नमः स्वाहा जातो ततो जागृय सम्पन्नं विधं प्रारब्धमिदमुदय नमः स्वाहा सौभाग्यं चैव दृश्यते ललाटं नमः स्वाहा तत्सर्वं प्रसादेन तेन जप्यमिदं शुभं नमः स्वाहा सनेश्वजपमान्येऽस्मिन् गोत्रे सम्पत्तिरुक्षकै नमः स्वाहा भवत्यैव स्वग्रापि ततः प्रारब्धमेव च नमः स्वाहा ऐश्वर्यप्रसादेन सौभाग्यमार्गसम्पदा नमः स्वाहा शत्रुहानि परोमोक्षं स्तुतये न किं च दर्जनै नमः स्वाहा अदं कीलकं महादेवी दिव्याङ्गलशरणारविन्दार्पणमस्तु तथास्तु अथ प्रधानार्जवागः प्रारम्भः ॐ भूस्वाहा ॐ भवस्वाहा ॐ सुवस्वाहा ॐ महस्वाहा ॐ भूर्भुवस्वस्वाहा पुष्पे प्रजापतये नमो नमः महादेवतायै नमो नमः अथ प्रधानार्जवागः प्रारम्भः మీరు ఒక గిన్నె పెట్టుకోండి అట్లా మనం వేసుకోవాలి మళ్ళీ నేను వేస్తాను చెప్పట్లేదు కాఫీ సంగతి తిన్నారు కదా మేము అసలు తెలియదు ఉదయం నుంచి ఉపవాసం తర్వాత ఇంకా అంతే మంచిగా తాగుతారని తాగండి మంచిగా తాగుతారని తాగండి తినండి అందుకే అది వంట ఒకటి
అమ్మవారు స్టార్ట్ అవుతుందా? అదే 2.5 hours time పడుతుంది. నేను తీసుకొని లోపల పెట్టుకున్నా బ్రేక్ తీసుకున్నారంటే 5 నిమిషాలు తీసుకోండి ఇంకా అప్పుడు నాకు లేట్ అవుతుందని తెలుసా అందుకే జరుగుతున్న చేతి ప్రసాదాలు చేయాలి. 2 వేయాలా? వాహనప్పుడు వేయాలి సార్. అదే. అప్పుడే వేయాలి అప్పుడే వచ్చేది ఆయన కూడా పడాలి, ఇది కూడా పడాలి. రాక్షసులే పోతాయంట పైన పట్టి. మేలు కాశీ కాశీ అండ్ రామేశ్వరం అది ఇష్టం అసలు లోపల ఇష్టం. మేలోనేగా అదిగా జ్యేష్ఠమా అప్పుడు అదిగా ఇష్టం. డేట్స్ కనుకోమా ఇంకా ఏది కాలేదు. రెండు ఏం తెలియదు వాళ్ళ చేతిలో ఉంది. తెలిసినప్పుడు నాకు మెసేజ్ పెట్టాడు రెండు పెట్టాడు ఆంటీ గారు చెప్పండి సార్. ఆంటీ బిజీ ఉంది మర్చిపోతారని చెప్తాను తప్పకుండా ఈశ్వరి ఏమో డౌట్ ఈశ్వరిది వాళ్ళ పాప బిజీగా ఉంటుంటారు కొన్ని ప్రోగ్రామ్ రాలేదు అంటే అన్ని తెచ్చుకోకుండా కానీ కాసేపు 9 days ఇచ్చారంటే చేయొచ్చు తప్ప 3 days నాకు కుదిరితే నేను కూడా వస్తాను రామేశ్వరం రెండు పెట్టేసి రామేశ్వరం ఉజ్జయిని కూడా చెప్పండి కుదిరితే వస్తాను అక్కడనే ఏంది వారం రోజులు రెడీ చేస్తే మీరు లేదా? కొంచెం వేరే పనులు జరుగుతుంది. కట్టుకోమన్నాడు కట్ చేసుకొని తినాలని ఇష్టం కానీ వేరే ఇచ్చారు ఇంట్లో పెట్టేయాలి ఒక చాప్టర్ అయిపోయింది ఒకసారి ఇచ్చిన తర్వాత ఇంటి చదువు పొద్దున్న తీసుకోవాలి కదా అమ్మటే వాళ్ళని ఇక్కడ అమ్మటే మహేశ్వరి అంబిక గారు మహేష్ అన్న భార్య మహేష్ గారు ప్రసాద్ తీసుకో మా మాట తీసుకో లడ్డు మొత్తం సెట్ అయ్యేటప్పుడే తినేది ఉంటే పైకి లేసి తిని కూతురు చేతులు కడుక్కున్న తర్వాత కూర్చొని చేయాలి. అలా కూర్చొని తినకూడదు సరేనా? ఆడే కూర్చొని ఆయన్ని అపవిత్రం చేయకూడదు. ఆయన తిన్నారు లేచి కలుపుకోవాలి. అక్కడ కొంచెం జనాలు ముడి వేసుకోండి అందరూ.
ఎలా ముడి వేసుకోవాలి కొంచెం పూలు పెట్టుకోండి చేతులు గాజులు వేసుకోండి చిన్న ఎవడయ్యాలంటే ఐశ్వర్య నీకే నీకు చెప్పేది. కొనాలి వదిలిపెట్టొద్దు అని అర్థం చివర్లు వదలొద్దు అట్లా కాదు మెల్లగండి మెల్లగా అట్లా పడితే మళ్ళీ పిల్లలంతా పిల్లలంతా నువ్వు కూడా ఎట్లా వేసుకుంటావు? ఇట్లా. మంత్రం కూడా సరే ఇట్లా. ఎంత దుడుచుకుంటావు? అలా కాఫీ దగ్గర అక్కడ ఉంది కాఫీ అయింది ఎవరికైనా ఇవ్వాలి దోషం. ఎందుకంటే ఆజాన్ బాబు ఇష్టమూర్తి లాంటి కలిగిన వాడు సరే. ఇక్కడ పెట్టు బాగా తెచ్చుకున్నా టైం వీళ్ళు స్టార్ట్ చేయకపోతే నిన్ను కూడా చెప్పింది తెలంగాణ వేసుకోమని చెప్పారు నీకు కొందరు చెప్పలేదు అట్లా కాదు వేసుకో ముడేసేసుకోండి తెచ్చినా కాఫీ తాగే వాళ్ళు అక్కడ వెళ్ళి తాగండి హ్యాపీ తాగుతావా? ఆ,